अथ तस्रोतसां विमानं व्याख्यास्यामः इति हस्माः भगवानात्रेयः। यावन्तः पुरुषे मूर्तिमन्तो भावविशेषाः यावन्तः पुरुषे मूर्तिमन्तो भावविशेषाः तावन्त एवास्मिन् स्रोतसां प्रकारविशेषाः तावन्त एवास्मिन् स्रोतसां प्रकारविशेषाः सर्वे हि भावा पुरुषे नान्तरेण स्रोतांस्यभिनिर्वर्तन्ते। सर्वे हि भावा पुरुषे नान्तरेण स्रोतांस्यभिनिर्वर्तन्ते। क्षयं वाप्यभिगच्छन्ति क्षयं वाप्यभिगच्छन्ति। स्रोतांसि खलु परिणाममापद्यमानानां धातूनामभिवाहीनि भवन्त्ययनार्थेन। स्रोतांसि खलु परिणाममापद्यमानानां धातूनामभिवाहीनि भवन्त्ययनार्थेन। अपि चैके स्रोतसामेव समुदयं पुरुषमिच्छन्ति। अपि चैके स्रोतसामेव समुदयं पुरुषमिच्छन्ति। सर्वगतत्वात् सर्वगतत्वात् सर्वसरत्वाच्च दोषप्रकोपणप्रशमनानां सर्वसरत्वाच्च दोषप्रकोपणप्रशमनानां न त्वेतदेवं न त्वेतदेवं यस्य हि स्रोतांसि यस्य हि स्रोतांसि यच्च वहन्ति यच्च वहन्ति यच्चावहन्ति यच्चावहन्ति यत्र चावस्थितानि यत्र चावस्थितानि सर्वं तदन्यत्तेभ्यः सर्वं तदन्यत्तेभ्यः अतिबहुत्वात् खलु अतिबहुत्वात् खलु केचिदपरिसङ्ख्येयान्याचक्षते स्रोतांसि केचिद् अपरिसङ्ख्येयान्याचक्षते स्रोतांसि परिसङ्ख्येयानि पुनरन्ये परिसङ्ख्येयानि पुनरन्ये तेषां तु खलु स्रोतसां तेषां तु खलु स्रोतसां यथा स्थूलं कतिचित् प्रकारान् मूलतश्च यथा स्थूलं कतिचित् प्रकारान् मूलतश्च प्रकोपविज्ञानतश्चानुव्याख्यास्यामः प्रकोपविज्ञानतश्चानुव्याख्यास्यामः ये भविष्यन्त्यलमनुक्तार्थज्ञानाय ज्ञानवताम् ये भविष्यन्त्यलमनुक्तार्थज्ञानाय ज्ञानवताम् विज्ञानाय चाज्ञानवताम् विज्ञानाय चाज्ञानवताम् तद्यथा तद्यथा प्राणोदकान्नरसरुधिरमांसमेदोऽस्थिमज्जशुक्रमूत्रपुरीषस्वेदवहानीति प्राणोदकान्नरसरुधिरमांसमेदोऽस्थिमज्जशुक्रमूत्रपुरीषस्वेदवहानीति वातश्लेष्मणां पुनः सर्वशरीरचराणां वातपित्तश्लेष्मणां पुनः सर्वशरीरचराणां सर्वाणि स्रोतांस्ययनभूतानि सर्वाणि स्रोतांस्ययनभूतानि तद्वदतीन्द्रियाणां पुनः सत्त्वादीनां तद्वदतीन्द्रियाणां पुनः सत्त्वादीनां केवलं चेतनावच्छरीरमयनभूतमधिष्ठानभूतं च केवलं चेतनावच्छरीरमयनभूतमधिष्ठानभूतं च तदेतत् स्रोतसां प्रकृतिभूतत्वान्न विकारैरुपसृज्यते शरीरम् तदेतत् स्रोतसां प्रकृतिभूतत्वान्न विकारैरुपसृज्यते शरीरम् तत्र प्राणवहानां स्रोतसां हृदयं मूलं महास्रोतश्च तत्र प्राणवहानां स्रोतसां हृदयं मूलं महास्रोतश्च प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति
तद्यथा तद्यथा अतिसृष्टमतिबद्धं कुपितमल्पाल्पमभीक्ष्णं वा अतिसृष्टमतिबद्धं कुपितमल्पाल्पमभीक्ष्णं वा सशब्दशूलमुच्छ्वसन्तं दृष्ट्वा सशब्दशूलमुच्छ्वसन्तं दृष्ट्वा प्राणवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् प्राणवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् उदकवहानां स्रोतसां तालुमूलं क्लोम च उदकवहानां स्रोतसां तालुमूलं क्लोम च प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति तद्यथा तद्यथा जिह्वाताल्वोष्ठकण्ठक्लोमशोषं जिह्वाताल्वोष्ठकण्ठक्लोमशोषं पिपासां चातिप्रवृद्धां दृष्ट्वा पिपासां चातिप्रवृद्धां दृष्ट्वा उदकवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् उदकवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् अन्नवहानां स्रोतसामामाशयो मूलं वामं च पार्श्वम् अन्नवहानां स्रोतसामामाशयो मूलं वामं च पार्श्वम् प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति तद्यथा तद्यथा अनन्नाभिलषणमरोचकविपाकौ अनन्नाभिलषणमरोचकविपाकौ छर्दिं च दृष्ट्वा अन्नवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् अन्नवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् रसवहानां स्रोतसां हृदयं मूलं दश च धमन्यः रसवहानां स्रोतसां हृदयं मूलं दश च धमन्यः शोणितवहानां स्रोतसां यकृन्मूलं प्लीहा च शोणितवहानां स्रोतसां यकृन्मूलं प्लीहा च मांसवहानां च स्रोतसां स्नायुर्मूलं त्वक् च मांसवहानां च स्रोतसां स्नायुर्मूलं त्वक् च मेदोवहानां स्रोतसां वृक्कौ मूलं वपावहनं च मेदोवहानां स्रोतसां वृक्कौ मूलं वपावहनं च अस्थिवहानां स्रोतसां मेदोमूलं जघनं च अस्थिवहानां स्रोतसां मेदोमूलं जघनं च मज्जवहानां स्रोतसाम् अस्थीनिमूलं सन्धयश्च मज्जवहानां स्रोतसामस्थीनिमूलं सन्धयश्च शुक्रवहानां स्रोतसां वृषणौ मूलं शेफश्च शुक्रवहानां स्रोतसां वृषणौ मूलं शेफश्च प्रदुष्टानां तु खल्वेषां रसादिवः स्रोतसां प्रदुष्टानां तु खल्वेषां रसादिवः स्रोतसां विज्ञानान्युक्तानि विविधाशितपीतीये विज्ञानान्युक्तानि विविधाशितपीतीये यान्येव हि धातूनां प्रदोषविज्ञानानि यान्येव हि धातूनां प्रदोषविज्ञानानि तान्येव यथा स्वं प्रदुष्टानां धातुस्रोतसां तान्येव यथा स्वं प्रदुष्टानां धातुस्रोतसां मूत्रवहानां स्रोतसां बस्तिर्मूलं वंक्षणौ च मूत्रवहानां स्रोतसां बस्तिर्मूलं वंक्षणौ च प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति तद्यथा तद्यथा अतिसृष्टमतिबद्धं अतिसृष्टमतिबद्धं प्रकुपितमल्पाल्पमभीक्ष्णं वा
प्रकुपितमल्पाल्पमभीक्ष्णं वा बहलं सशूलं मूत्रयन्तं दृष्ट्वा बहलं सशूलं मूत्रयन्तं दृष्ट्वा मूत्रवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् मूत्रवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् पुरीषवहानां स्रोतसां पक्वाशयो मूलं स्थूलगुदं च पुरीषवहानां स्रोतसां पक्वाशयो मूलं स्थूलगुदं च प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति तद्यथा कृच्छ्रेणाल्पाल्पं कृच्छ्रेणाल्पाल्पं सशब्दशूलमतिद्रवमतिग्रथितमतिबहु सशब्दशूलमतिद्रवमतिग्रथितमतिबहु चोपविशन्तं दृष्ट्वा पुरीषवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् पुरीषवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् स्वेदवहानां स्रोतसां मेदोमूलं लोमकूपाश्च स्वेदवहानां स्रोतसां मेदोमूलं लोमकूपाश्च प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति प्रदुष्टानां तु खल्वेषामिदं विशेषविज्ञानं भवति तद्यथा अस्वेदनमतिस्वेदनं पारुष्यमतिश्लक्ष्णतामङ्गस्य परिदाहं लोमहर्षं च दृष्ट्वा स्वेदवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् स्वेदवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् स्रोतांसि शिराः धमन्यः रसायन्यः रसवाहिन्यः नाड्यः पन्थानः मार्गाः शरीरच्छिद्राणि संवृतानि स्थानानि आशयाः निकेताश्चेति शरीरधात्ववकाशानां लक्ष्याणां नामानि भवन्ति शरीरधात्ववकाशानां लक्ष्याणां नामानि भवन्ति तेषां प्रकोपात् स्थानस्थाश्चैव मार्गगाश्च शरीरधातवः प्रकोपमापद्यन्ते इतरेषां प्रकोपादितराणि च स्रोतांस्येव धातवश्च धातूनेव प्रदूषयन्ति प्रदुष्टाः तेषां सर्वेषामेव वातपित्तश्लेष्माणः प्रदुष्टा दूषयितारो भवन्ति दोषस्वभावादिति भवन्ति चात्र क्षयात् सन्धारणाद्रौक्ष्याद् व्यायामात् क्षुधितस्य च प्राणवाहीनि दुष्यन्ति स्रोतांस्यन्यैश्च दारुणैः
औष्ण्यादामाद्भयात्पानादतिशुष्कान्नसेवनात् औष्ण्यादामाद्भयात्पानादतिशुष्कान्नसेवनात् अम्बुवाहिनी दुष्यन्ति तृष्णायाश्चातिपीडनात् अम्बुवाहिनी दुष्यन्ति तृष्णायाश्चातिपीडनात् अतिमात्रस्य चाकाले चाहितस्य च भोजनात् अतिमात्रस्य चाकाले चाहितस्य च भोजनात् अन्नवाहिनी दुष्यन्ति वैगुण्यात् पावकस्य च अन्नवाहिनी दुष्यन्ति वैगुण्यात् पावकस्य च गुरुशीतमतिस्निग्धमतिमात्रं समश्नताम् गुरुशीतमतिस्निग्धमतिमात्रं समश्नताम् रसवाहिनी दुष्यन्ति विदाहीन्यन्नपानानि स्निग्धोष्णानि द्रवाणि च विदाहीन्यन्नपानानि स्निग्धोष्णानि द्रवाणि च रक्तवाहिनी दुष्यन्ति भजतां चातपानलौ रक्तवाहिनी दुष्यन्ति भजतां चातपानलौ अभिष्यन्दीनि भोज्यानि स्थूलानि च गुरूणि च अभिष्यन्दीनि भोज्यानि स्थूलानि च गुरूणि च मांसवाहिनी दुष्यन्ति भुक्त्वा च स्वपतां दिवा मांसवाहिनी दुष्यन्ति भुक्त्वा च स्वपतां दिवा अव्यायामाद्दिवा स्वप्नान् मेद्यानां चातिभक्षणात् अव्यायामाद्दिवा स्वप्नान् मेद्यानां चातिभक्षणात् मेदोवाहिनी दुष्यन्ति वारुण्याश्चातिसेवनात् मेदोवाहिनी दुष्यन्ति वारुण्याश्चातिसेवनात् व्यायामादतिसंक्षोभादस्थनामतिविघट्टनात् व्यायामादतिसंक्षोभादस्थनामतिविघट्टनात् अस्थिवाहिनी दुष्यन्ति वातलानां च सेवनात् अस्थिवाहिनी दुष्यन्ति वातलानां च सेवनात् उत्पेषादत्यभिष्यन्दादभिघातात् प्रपीडनात् उत्पेषादत्यभिष्यन्दादभिघातात् प्रपीडनात् मज्जवाहिनी दुष्यन्ति विरुद्धानां च सेवनात् मज्जवाहिनी दुष्यन्ति विरुद्धानां च सेवनात् अकालयोनिगमनान्निग्रहादतिमैथुनात् अकालयोनिगमनान्निग्रहादतिमैथुनात् शुक्रवाहिनी दुष्यन्ति शस्त्रक्षाराग्निभिस्तथा शुक्रवाहिनी दुष्यन्ति शस्त्रक्षाराग्निभिस्तथा मूत्रितोदकभक्ष्यस्त्रीसेवनान्मूत्रनिग्रहात् मूत्रितोदकभक्ष्यस्त्रीसेवनान्मूत्रनिग्रहात् मूत्रवाहिनी दुष्यन्ति क्षीणस्याभिक्षतस्य च मूत्रवाहिनी दुष्यन्ति क्षीणस्याभिक्षतस्य च सन्धारणादत्यशनादजीर्णाध्यशनात् तथा सन्धारणादत्यशनादजीर्णाध्यशनात् तथा वर्चोवाहिनी दुष्यन्ति दुर्बलाग्नेः कृशस्य च वर्चोवाहिनी दुष्यन्ति दुर्बलाग्नेः कृशस्य च व्यायामादतिसन्तापाच्छीतोष्णाक्रमसेवनात् व्यायामादतिसन्तापाच्छीतोष्णाक्रमसेवनात् स्वेदवाहिनी दुष्यन्ति क्रोधशोकभयैस्तथा स्वेदवाहिनी दुष्यन्ति क्रोधशोकभयैस्तथा आहारश्च विहारश्च यस्याद्दोषगुणैः समः
आहारश्च विहारश्च यस्याद्दोषगुणैः समः धातुभिर्विगुणश्चापि स्रोतसां सप्रदूषकः धातुभिर्विगुणश्चापि स्रोतसां स प्रदूषकः अतिप्रवृत्तिः सङ्गो वा शिराणां ग्रन्थयोऽपि वा अतिप्रवृत्तिः सङ्गो वा शिराणां ग्रन्थयोऽपि वा विमार्गगमनं चापि स्रोतसां दुष्टिलक्षणम् विमार्गगमनं चापि स्रोतसां दुष्टिलक्षणम् स्वधातुसमवर्णानि वृत्तस्थूलान्यणूनि च स्वधातुसमवर्णानि वृत्तस्थूलान्यणूनि च स्रोतांसि दीर्घाण्याकृत्या प्रतानसदृशानि च स्रोतांसि दीर्घाण्याकृत्या प्रतानसदृशानि च प्राणोदकान्नवाहानां दुष्टानां श्वासिकी क्रिया प्राणोदकान्नवाहानां दुष्टानां श्वासिकी क्रिया कार्या तृष्णोपशमनी तथैवामप्रदोषिकी कार्या तृष्णोपशमनी तथैवामप्रदोषिकी विविधाशितपीतीये रसादीनां यदौषधम् विविधाशितपीतीये रसादीनां यदौषधम् रसादिस्रोतसां कुर्यात् तद्यथा स्वमुपक्रमम् रसादिस्रोतसां कुर्यात् तद्यथा स्वमुपक्रमम् मूत्रविट्स्वेदवाहानां चिकित्सा मौत्रकृच्छ्रिकी मूत्रविट्स्वेदवाहानां चिकित्सा मौत्रकृच्छ्रिकी तथातिसारिकी कार्या तथा ज्वरचिकित्सिकी तथातिसारिकी कार्या तथा ज्वरचिकित्सिकी तत्र श्लोकाः त्रयोदशानां मूलानि स्रोतसां दुष्टिलक्षणम् त्रयोदशानां मूलानि स्रोतसां दुष्टिलक्षणम् सामान्यं नाम पर्यायाः कोपनानि परस्परम् सामान्यं नाम पर्यायाः कोपनानि परस्परम् दोषहेतुः पृथक्त्वेन भेषजोद्देश एव च दोषहेतुः पृथक्त्वेन भेषजोद्देश एव च स्रोतो विमाने निर्दिष्टस्तथा चादौ विनिश्चयः स्रोतो विमाने निर्दिष्टस्तथा चादौ विनिश्चयः केवलं विदितं यस्य शरीरं सर्वभावतः केवलं विदितं यस्य शरीरं सर्वभावतः शारीराः सर्वरोगाश्च सकर्मसु न मुह्यति शारीराः सर्वरोगाश्च सकर्मसु न मुह्यति इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने स्रोतो विमानं नाम पञ्चमोऽध्यायः।